ನಮಸ್ಕಾರ ಭಕ್ತರೇ ಇಂದು ಧನುರ್ಮಾಸದ ಭಾನುವಾರ ಈ ಭಾನುವಾರದ ವಿಶೇಷತೆಯೆಂದರೆ ಈ ಭಾನುವಾರದಂದು ವೃದ್ಧಿಯೋಗವೂ ಇದೆ ಇಂದು ನಾವು ಸೂರ್ಯದೇವರ ಮಂತ್ರವನ್ನು ಕೇಳೋಣ ಈ ಮಂತ್ರವು ಅಂಧಕಾರ ಅಂದರೆ ಜೀವನದ ಕತ್ತಲೆಯನ್ನು ನಾಶ ಮಾಡುತ್ತದೆ ರೋಗಗಳನ್ನು ವಾಸಿ ಮಾಡುತ್ತದೆ ಮನಸ್ಸನ್ನು ಶುದ್ಧಗೊಳಿಸುತ್ತದೆ ಹಾಗೂ ದೋಷಗಳನ್ನು ಪರಿಹಾರ ಮಾಡುತ್ತದೆ ಇಂದು ಈ ಮಂತ್ರವನ್ನು ಭಕ್ತಿಯಿಂದ ಬೆಳಿಗ್ಗೆ ಹಾಗೂ ಸಂಜೆ ಕೇಳಿ ಇಂದಿನ ಭಗವದ್ಗೀತೆಯ ಜ್ಞಾನ ಹೀಗಿದೆ ಈ ಶ್ಲೋಕದಲ್ಲಿ ಯಾರು ಕಳ್ಳ ಎಂದು ಶ್ರೀಕೃಷ್ಣ ದೇವರು ಹೇಳುತ್ತಿದ್ದಾರೆ ಶ್ಲೋಕ ಮತ್ತು ಅದರ ಅರ್ಥ ಹೀಗಿದೆ ಇಷ್ಟಾನ್ ಭೋಗಾನ್ ಹಿ ವೋ ದೇವಾ ದಾಸ್ಯಂತೆ ಯಜ್ಞ ಭಾವಿತ ತೈದರರ್ಥಾನ ಪ್ರದಾಯೇಭ್ಯೋ ಯು ಭುಂಕ್ತೆ ಸ್ತೇನ ಏವ ಸಹ ಈ ಶ್ಲೋಕದ ಅರ್ಥ ಏನೆಂದರೆ ಯಜ್ಞಗಳಿಂದ ಸಂತುಷ್ಟರಾದ ದೇವತೆಗಳು ನಿಮಗೆ ಇಚ್ಛಿತ ಭೋಗಗಳನ್ನು ಕೊಡುತ್ತಾರೆ ಅವರಿಂದ ಕೊಡಲ್ಪಟ್ಟದ್ದನ್ನು ಅವರಿಗೆ ಕೊಡದೆ ಯಾವನು ತಾನೇ ಉಪಭೋಗಿಸುವನು ಅವನು ಕಳ್ಳನೇ ಸರಿ ಎಂದು ಮಂತ್ರ ಜಪಿಸುವ ಮೊದಲು ನನ್ನದೊಂದು ವಿನಂತಿ ಭಕ್ತರೆ ನೀವು ಚಾನಲಿಗೆ ಹೊಸದಾಗಿ ಬಂದಿದ್ದರೆ ಅನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ ಹತ್ತಿರದ ಬೆಲ್ ಬಟನ್ ಅನ್ನು ಒತ್ತಿ ಮಂತ್ರ ಕೇಳುವಾಗ ಓಂ ಭಾಸ್ಕರಾಯ ನಮಃ ಎಂದು ಕಮೆಂಟ್ ಮಾಡಿ ಮತ್ತು ವಿಡಿಯೋಗೆ ಲೈಕ್ ಮಾಡಿ ಸ್ನೇಹಿತರೆ ಕಣ್ಣು ಮುಚ್ಚಿ ಮಂತ್ರವನ್ನು ಪೂರ್ತಿ ನೂರ ಎಂಟು ಬಾರಿ ಕೇಳಿ अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो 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 ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तताभो ममापि नाशयासु देहचित्तदोषताम् अन्धकारनाशकोऽपि रोगनाशकस्तता भो ममापि नाशयाशु देहचित्तदोषताम्